श्री आदित्यस्तोत्रम् उदयाचले मागत्ये वेदरूपमनामयां तुष्टाव पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् सतु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टाव पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् सतु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टाव पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् सतु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टाव पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् सतु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टाव पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् सतु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टाव पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् सतु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टाव पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् सतु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टाव पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् सतु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टाव पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे सदा
वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् स तु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टां पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे स सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् स तु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टां पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे स सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् स तु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टां पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे स सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् स तु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टां पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे स सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् स तु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टां पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे स सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् स तु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टां पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे स सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् स तु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः उदयाचले मागत्ये वेदरूपमनामयां तुष्टां पर्या भक्तया वालखिल्यादिभ्रीवितां देवासुरे स सदा वन्ध्यं ग्रहैश्चि परिवेष्टितां ध्यायन् स तु वन्पठन् नाम यस्य सूर्यकवचं सदा घृणिः पातु शिरोदेशां सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः श्री आदित्यस्तोत्रं सम्पूर्णम्।